नियतिकृतनियमरहितां ह्लादैकमयीमनन्यपरतन्त्रां नवरसरुचिरां निर्मितिमादधति भारती कवेर्जयति। गते दिने बृहस्पतिवासरे अस्मिन्नेव समये पर्यायालंकारः विचारितः। तत्र निष्कर्षरूपेण कथितं यत् एकस्य वस्तुनः अनेकेषु अधिकरणेषु भवनं करणं च प्रथमः पर्यायः वर्तते। एवं अनेकस्य वस्तुनः एकस्मिन् अधिकरणे भवनं करणं च द्वितीयः पर्यायः अस्ति। एवं द्विविधः पर्यायालंकारः गतदिने विचारितः। अद्य अग्रिमस्य अलंकारस्य अवसरः वर्तते। अग्रिमः अलंकारः अनुमानम् अस्ति। तत्र अनुमानालंकारस्य लक्षणम् एवं वर्तते। अनुमानं तदुक्तं यत् साध्य साधनयोः वचः साध्यं च साधनं च साध्य साधने तयोः साध्य साधनयोः यत् वचः वचनं वर्तते यत् प्रतिपादनं वर्तते तत् अनुमानम् अस्ति। एवं साध्य साधनयोः वचः इति उद्देश्यदलं वर्तते, विधेयदलं वर्तते अनुमानम्। तत् अनुमानम् यत् वर्तते साध्य साधनयोः वचनं प्रतिपादनं तत् अनुमानम्। अनेन सूच्यते यत् अस्मिन् अलंकारे साध्यस्य साधनस्य च वर्णनं भवति। अत्र प्रश्नः भवति साध्यं किं वर्तते साधनं च किं वर्तते ययोः वचः अनुमानम् उच्यते। तर्हि साधनस्य वचनं क्रियते। साध्य शब्दः योग शक्त्या बोधयति साधयितुं योग्यः यः भवति स साध्यः उच्यते। साध्यते अनेन इति साधनम्। अत्र कर्मणि अत्र करणे ल्युट् स्वीकर्तव्यः।
तो येन कश्चित् पदार्थः कुत्रचित् साध्यते स तत्साधनम उच्यते। और यह पदार्थ साध्यते स भवति पदार्थ साध्यम, सामान्येन साध्यम इति उच्यते। यथा एतत् अनुमान वाक्यम प्रसिद्धम अस्ति, पर्वतो वह्निमान् धूमात्। अत्र पर्वते वह्निः साध्यते, पर्वते ही वह्निः कदाचित् भवति कदाचित् न भवति। पर्वते वह्नेः सन्देहः भवति, सन्देह विषयः एव अनुमान प्रमाणस्य विषयः भवति। यह पदार्थ निश्चितः भवति अथवा पूर्णतया अज्ञातः भवति। तत्र अनुमानस्य प्रवृत्तिः न भवति। पर्वते वह्निः कदाचित् भवति कदाचित् न भवति, स वर्तते साध्यः कंचित प्रति उच्यते कि अरे शृणु अस्मिन् पर्वते वह्निः अस्ति। तर्हि वह्निः अस्ति, अत्र कथं वक्तुं शक्यते? तत्र धूमः यः वर्तते स साधनत्वेन उच्यते कि यतो हि यत्र धूमः अस्ति, पर्वते वह्निः वर्तते, धूमात् अत्र धूमः अस्ति। तो धूमेन पर्वते वह्निः साध्यते, अतः धूमः अस्ति साधनम्, वह्निः वर्तते साध्यः। धूमः साध्यः न भवति, धूमस्तु प्रत्यक्ष प्रमाणेनैव सिद्धः भवति। यः वक्ता वर्तते तस्य पुरः धूमः भवति। तो धूमः साध्यः नास्ति। धूमं दृष्ट्वा कश्चित् पुरुषः तत्र पर्वते वह्निम् अनुमिनोति। यदा पूर्वं स्वयं धूमं प्रत्यक्षीकरोति, पर्वते वह्निम् अनुमिनोति, तदा स अन्यं प्रति बोधयति कि पर्वतः वह्निमान् अस्ति धूमात्। तो पर्वतो वह्निमान् धूमात् इति वचन प्रयोगः, शब्द प्रयोगः यः उच्यते स परार्थानुमानम् उच्यते। यतो हि कश्चित् पुरुषः स्वयं अनुमितं पदार्थं अन्यं प्रति अनुमापयितुं वाक्यं प्रयुङ्क्ते। अतः परार्थानुमानं यत् अस्ति तेनैव अनुमानालंकारः अत्र संबद्धः। यतो हि काव्ये शब्द प्रयोगः भवति। अत्र साधनस्य लक्षणं किम अस्ति इति काव्य प्रकाशे उच्यते। पक्ष धर्मान्वय व्यतिरेकित्वेन
त्रिरूपो हेतुः साधनम्। अत्र त्रिरूपः हेतुः साधनं भवति। त्रीणि रूपाणि यस्य स पदार्थः यः हेतुः वर्तते स साधनम् उच्यते। तस्य त्रीणि रूपाणि कानि सन्ति तर्हि उच्यते पक्षधर्मान्वय व्यतिरेकित्वम्। अत्र त्व प्रत्ययः द्वन्द्व समासस्य अन्ते श्रूयमानः वर्तते। एवं इनि प्रत्ययः यत्र अस्ति तो इनि प्रत्ययः अपि अन्ते श्रूयमानं वर्तते। तर्हि अत्र समासः भवति पक्षधर्मः अन्वयः व्यतिरेकश्च पक्षधर्मान्वय व्यतिरेकाः। ते सन्ति अस्य इति पक्षधर्मान्वय व्यतिरेकी। पक्षधर्मान्वय व्यतिरेकिनः भावः पक्षधर्मान्वय व्यतिरेकित्वम्। तो एवं इत्वम् इनि प्रत्ययः त्व प्रत्ययः अन्ते द्वन्द्वान्ते श्रूयमानः अस्ति। अतः प्रत्येकम् अन्वयः कर्तव्यः। तत्र इनि प्रत्ययस्य अन्वयः योग्यतया अन्वय पदेन व्यतिरेक पदेन च वर्तते, किंतु त्व प्रत्ययस्य अन्वयः प्रत्येकम् अस्ति। तर्हि अर्थः भवति पक्षधर्मत्वेन अन्वयित्वेन व्यतिरेकित्वेन च त्रिरूपो हेतुः साधनम्। यह हेतुः भवति तत्र त्रीणि रूपाणि भवन्ति पक्षधर्मत्वम्, अन्वयित्वम्, व्यतिरेकित्वम् च। पक्षधर्मता वर्तते पक्षे विद्यमानता। अत्र तु अनुमानस्य महान् विषयः न्यायशास्त्रे प्रसिद्धः एव वर्तते। तथापि सामान्येन अनुमानम् अलङ्कारं ज्ञातुं पक्ष सपक्ष विपक्षाणां ज्ञानम् आवश्यकम्। तत्र पक्ष इति शब्दः पारिभाषिकः अस्ति, यस्मिन् साध्यस्य अनुमानं भवति, यस्मिन् साध्यस्य संदेहः भवति स भवति पक्षः। यथा पर्वतो वह्निमान् धूमात् इत्यत्र पर्वतः वर्तते पक्षः। अस्मिन् अनुमाने पर्वतः पक्षः अस्ति, यतो हि वह्निः वर्तते साध्यः। स वह्निरूपः साध्यः पदार्थः पर्वते संदिग्धः भवति। स कदाचित् तत्र भवति, कदाचित् न भवति। तो यत्र साध्यस्य अनुमानं भवति अथवा यत्र साध्यस्य संदेहः वर्तते स उच्यते पक्षः। संदिग्ध साध्यः पक्षः,
संदिग्ध साध्यवान पक्षः, तो पर्वतः अस्ति पक्षः। एवं पक्षे धूमः यः वर्तते, तो धूमस्य पर्वतेऽपि वृत्तिता भवति। पक्षधर्मता नाम पक्षवृत्तिता, पक्षे विद्यमानता। तो धूमे पर्वत रूपे पक्षे विद्यमानता भवति। तो पक्ष वृत्तिता या वर्तते, पक्ष सत्वम यत् वर्तते, तत् हेतोः साधनस्य एकं स्वरूपं वर्तते, स पक्षे स्यात्। एवं द्वितीयं स्वरूपं वर्तते सपक्ष धर्मत्वम, अर्थात सपक्ष वृत्तित्वम। सपक्षेपि यह हेतु भवेत्। तो धूमः यह वर्तते स सपक्षे तिष्ठति। सपक्ष शब्दस्य पारिभाषिकः अर्थः वर्तते यत्र साध्यः निश्चितः भवति, कि यत्र साध्यस्य निश्चयः एव भवति स निश्चित साध्यः, अर्थात अथवा निश्चित साध्यवान यः वर्तते पदार्थः स अस्ति सपक्षः। तो महानसे बह्निः निश्चित रूपेण भवति। तो यत्र निश्चयः भवति साध्यस्य तत्र तस्य अनुमानं न प्रवर्तते। अतः केनचित् पूर्वं महानसे बह्निः अपि साक्षात्कृतः, पुनश्च धूमः अपि तत्र साक्षात्कृतः। तस्य एव पर्वते धूमदर्शनेन पर्वते बह्नेः व्याप्ति स्मरणात् पूर्वं संदेहः जायते। तो धूमः यः वर्तते स तत्रापि भवति यत्र साध्यो बह्निः निश्चित रूपेण वर्तते। अतः धूमे एकः धर्मः अस्ति सपक्ष सत्वम्, सपक्षे विद्यमानत्वम्, सपक्ष वृत्तित्वम्। तो सपक्ष वृत्तित्वम् यत् वर्तते तत् हेतोः द्वितीयं स्वरूपं वर्तते। तत् अत्र उक्तम् अन्वयित्वम्। अन्वयः उच्यते संबंधः। तो साध्येन अन्वयः यस्य वर्तते, तो साध्यान्वयी अत्र अस्ति धूमः। तो बह्नी रूप साध्यान्वयित्वं धूमे वर्तते। एवं साध्यान्वयित्वम् इति कथ्यताम्, अथवा सपक्ष वृत्तित्वम् उच्यताम्, अथवा सपक्ष सत्वम् उच्यताम्। एक एव अर्थः भवति। साध्यस्य अन्वयः तत्र भवेत्, साध्येन सम्बन्धः भवेत्। तर्हि यत्र साध्यः महानसे वर्तते बह्निः, तत्र तस्य धूमस्य अन्वयः अस्ति, सम्बन्धः अस्ति। अतः
साध्यान्वयित्व रूपः सपक्ष सत्व रूपः यह धर्मः स साधनस्य द्वितीयं स्वरूपम्। तो अन्वयित्वं द्वितीयं स्वरूपम्। तृतीयं स्वरूपं वर्तते व्यतिरेकित्वम्। यत्र बहनेः व्यतिरेकः भवति, व्यतिरेको नाम अभावः, बहनेः सम्बन्धस्य अभावः, तर्हि यत्र बहनेः सम्बन्धस्य अभावः भवति तत्र धूमस्यापि अभावः भवति, व्यतिरेकः भवति। तो यत्र साध्यस्य अभावः एव निश्चितः भवति स निश्चित साध्याभावः अथवा निश्चित साध्याभाववान यह पदार्थः स विपक्षः उच्यते। एवं विपक्षे वृत्तित्वस्य अभावः तृतीयं स्वरूपम् अस्ति हेतोः। यत्र साध्यः न तिष्ठेत् तत्र, यदि साधनं न तिष्ठेत् तदा तत्र साधनता भवति। तर्हि जलहृदे तडागे अभावः अस्ति बहने। तो यत्र तडागे बहनेः अभावः तत्र तडागे धूमस्यापि अभावः अस्ति, व्यतिरेकः अस्ति। अतः व्यतिरेकः अस्ति, अभावः अस्ति यस्य स व्यतिरेकी, और व्यतिरेकिनः भावः व्यतिरेकित्वम्। तर्हि व्यतिरेकित्वेन इति कथनेन मम्मटेन सूचितं यत् साधने विपक्षावृत्तित्वं भवेत्, विपक्षे अविद्यमानता भवेत्। तद्धूमे विपक्षे तडागादौ यत्र बहनी न भवति तत्र अविद्यमानत्वं वर्तते, असत्त्वं वर्तते। तो एवं विपक्षे अविद्यमानत्वं अवृत्तित्वं अथवा व्यावृतत्वम् इत्यादि उच्यते। तो व्यावृतत्व शब्देन, अविद्यमानत्व शब्देन, अवृत्तित्व शब्देन च एक एव अर्थः उच्यते। तद्धूमे त्रीणि रूपाणि सन्ति। पक्षवृत्तित्वम् अस्ति, सपक्षवृत्तित्वम् अस्ति, एवं विपक्षावृत्तित्वम् अथवा विपक्ष व्यावृत्तत्वं वर्तते। तो एतानि पक्षसत्व, सपक्षसत्व, विपक्ष व्यावृत्तत्वानि त्रीणि रूपाणि यस्य भवन्ति स त्रिरूपः हेतुः साधनम् उच्यते इति साधन पदार्थः मम्मटेन उक्तः। पुनः तत्र साध्यत्वं किं वर्तते?
साध्यः कः पदार्थः तर्हि उच्यते धर्मिणी अयोग व्यवच्छेदः। यह धर्मी वर्तते। अत्र धर्म शब्देन पर्वतो वह्निमान् धूमात् इत्यत्र धूमः ग्राह्यः। धूमः भवति धर्मः, यतो हि धूमः पर्वते तिष्ठति एवं च महानसे तिष्ठति। धूमः यत्र धर्मपदेन ग्राह्यः। धूमः तो धर्मी इति पदेन महानसोपि गृह्यते, पर्वतोपि गृह्यते, किंतु प्रकरणवशात् अत्र धर्मी पर्वतः पक्षः ग्राह्यः। तर्हि पर्वत रूपे धर्मिणी यह अयोगः वर्तते। योग शब्दस्य अर्थः अस्ति सम्बन्धः। अयोग शब्दस्य अर्थः वर्तते सम्बन्धाभावः। तर्हि वह्नेः पर्वते योगस्य संबंधस्य यः अभावः अस्ति, तस्य संबंधाभावस्य व्यवच्छेदः यः वर्तते स एव साध्यत्वम् अस्ति। तो धर्मिणी अयोग व्यवच्छेदः। धूम दर्शनेन धूम धर्मवती पर्वते वह्नेः संबंधा भावस्य निषेधः ज्ञायते। अर्थात वह्नेः संबंधा भावस्य निषेधः अर्थात निश्चयेन संबंधः। व्यवच्छेद शब्देन निषेधः एव अर्थः विवक्षितः। अयोग इत्यत्र नय इत्यनेन निषेधः एव अर्थः विवक्षितः। तो यत्र द्वौ नयर्थौ भवतः तत्र निश्चयेन तस्य सत्ता प्रतीयते, तस्य संबंधः निश्चयेन ज्ञायते। निषेधद्वयं प्रयुज्यते। संभाव्यमानः यः वर्तते अभावः तस्य निषेधाय। यथा कश्चित् कथयति रामः गच्छति इति उच्यते यदा, तदा श्रोता जानाति कि रामे गमनं भवति, किंतु कदाचित् स न एवं संभावयेत् श्रोता यत रामे गमनस्य अभावः अपि भवितुम् अर्हति। तो संभाव्यमानः यः वर्तते गमनस्य अभावः, तस्य निषेधाय न द्वयं प्रयुज्यते। यथा रामः न गच्छति इति न, रामः न गच्छति। रामः न गच्छति अर्थात रामे गमनस्य यः अयोगः वर्तते अभावः, तस्य अभावः प्रतिपाद्यते। अर्थात रामः निश्चयेनैव गच्छति, रामे गमन व्यापारः निश्चितः वर्तते। तत्र निषेधस्य कथंचिदपि संभावना कर्तुं न शक्यते। इत्थं संभाव्यमान निषेध व्यावर्तनाय न द्वयस्य प्रयोगः भवति। तथैव यत्र
धर्मिणी अयोगः सम्बन्धाभावः एव साध्यत्वम् इत्येव वक्तव्यम् आसीत्। पुनः सम्बन्धाभावस्य धर्मिणी योगः, धर्मिणी बहनेः योगः सम्बन्धः यः वर्तते स एव साध्यत्वम् अस्ति इत्येव वक्तव्यम् आसीत्। किन्तु तत्र योगस्य निषेधः कृतः, अयोगः इति उक्तम्, सम्बन्धाभावः उक्तः। सम्बन्धाभाव शब्देन सम्बन्धाभावस्य निषेधः व्यवच्छेद शब्देन उक्तः। एवं वह्न्यादौ तत्तदधिकरणे पर्वतादौ संबंधस्य निश्चेयता या वर्तते सा साध्यता साध्यत्वम् इति वक्तुं शक्यते। तो धर्मिणी अयोगच्छेद व्यवच्छेदः तर्हि कस्य, तर्हि उच्यते व्यापकस्य। अत्र साध्य साधनयोः मध्ये सामान्य रूपेण स्थूलतः ज्ञातुं शक्यते यस्य अधिकरणम् आधारः अधिकः भवति स व्यापकः उच्यते, और यस्य तदपेक्षया स्वल्पः आधारः भवति स व्याप्यः उच्यते। यथा अत्रैव वह्नि वर्तते व्यापकः, यतोहि वह्निः तत्रापि भवति यत्र धूमः भवति। तर्हि वह्निः धूमाधिकरणे पर्वतेऽपि भवति, धूमाधिकरणे महानसेऽपि भवति। एवं वह्निः तत्रापि तिष्ठति यत्र धूमः न तिष्ठति, धूमस्य अधिकरणता यत्र न भवति। यथा अयोगोलके वह्निः तिष्ठति किंतु धूमः न तिष्ठति। अतः अधिक देश वृत्तित्वम्, अधिक देशे विद्यमानत्वं यस्मिन् भवति स पदार्थः व्यापकः। अत्र व्यापक शब्देन साध्यः एव विवक्षितः। तो व्यापकः वर्तते वह्निः, तद् व्याप्यः वर्तते धूमः, यतोहि धूमः तदपेक्षया स्वल्पवृत्ति। तो अधिक देश वृत्तित्वं व्यापकत्वम् इति स्थूलतः स्वीकर्तुम् अत्र साहित्यिकैः शक्यते। यद्यपि न्यायशास्त्रे प्रमेयत्वेन तत्र वाच्यत्वेन प्रमेयत्वस्य इत्यादि अनुमानं भवति, तत्र अधिक देश वृत्तित्व रूपं लक्षणं व्यापकस्य न गच्छति। यतः तदर्थं तत्र स्वसमानाधिकरणात्यन्ताभावाप्रतियोगित्वम् एव व्यापकत्वम् इति स्वीकृतं। तत्सुकुमारवतीनां नीरसतया अत्र दुरूहतया अत्र न प्रतिपाद्यते। तो अधिक देश वृत्तित्वम् इति सामान्येन अत्र स्वीकरणीयं भवति। तो व्यापकस्य वह्न्यादेः धर्मिणी धूमादौ पर्वतादौ यः अयोगस्य व्यवच्छेदः वर्तते, सम्बन्धाभावस्य निषेधः वर्तते, तदेव साध्यत्वम् अस्ति। एवं मम्मटेन साध्य पदार्थः साधन पदार्थश्च विचारितः। तत्र
साध्य साधनयोः यत् वचः वर्तते तत् अनुमानम् उक्तम्। अनुमान शब्दः यः अस्ति तत्र यदि करणे ल्युट् स्वीक्रियते तर्हि अनुमीयते अनेन तत् अनुमानम्, अर्थात अनुमितेः यत् करणं भवति तत् अनुमानं भवति। यदि भावे लिप् स्वीक्रियते तर्हि अनुमितिः अनुमानं, तर्हि अनुमितिः ज्ञान विशेषः अत्र अर्थः भवति। अनुमान शब्दस्य द्विधा व्याख्यानम् उपलभ्यते। तत्र केचन कथयन्ति साध्य साधन वचनेन या अनुमितिः जायते त अनुमिति रूपम यत् ज्ञानम् तदेव अनुमानालंकारः अस्ति। अनुमिति रूपम ज्ञानम यद्यपि समवाय संबंधेन आत्मनिष्ठम् अस्ति तथापि विषयतया शब्द प्रतिपादिते अर्थेपि तिष्ठति, अतः अर्थालंकारत्वम् अनुमितेः सिद्ध्यति। अपरे आलंकारिकाः वदन्ति यत् नहि करणे ल्युट् स्वीकरणीयम्, अतः रसगंगाधरे उक्तम् अनुमिति करणम् अनुमानम्। अनुमितेः यत् करणं वर्तते साधनेषु तत्र प्रकृष्टं यत् साधनं वर्तते तत् अनुमितेः करणम् अनुमानम् अस्ति। करणं किम् अस्ति अनुमितेः? तर्हि उक्तं व्याप्ति प्रकारक लिंग निश्चयः। यथा यत्र बह्नि व्याप्यः धूमः इति यत् ज्ञानम् तस्मिन् ज्ञाने बह्नि व्याप्तिः प्रकारत्वेन मने भासते और धूमः विशेष्यत्वेन भासते, तो बह्नि व्याप्ति प्रकारकं ज्ञानम् अर्थात बह्नि व्याप्तः वर्तते धूमः। बह्निना नित्य संबद्धः अस्ति धूमः इति ज्ञानं वर्तते करणम्। अनेन करणेन अपरं ज्ञानं जन्यते, यह परामर्शः उच्यते कि बह्नि व्याप्य धूमवान् अयं पर्वतः। तो बह्नि व्याप्य धूमस्य वृत्तितायाः ज्ञानं परामर्शः उच्यते। परामर्शात् अनन्तरम् अनुमानं भवति, अर्थात पर्वते बह्नि अस्ति। तो ऐसा तो प्रक्रिया या वर्तते, दार्शनिकी वर्तते, सा इदानीं परित्यज्यते। अतः साध्य साधन वचन जन्या या अनुमितिः सा एव अनुमानम् अथवा अनुमितेः करणम् अनुमानम् इति लक्षणं पर्यवसन्नं भवति। सुकुमारमतीनां प्रत्ययाय मम्मटः एवं वदति कि साध्य साधनयोः कथनं यत् वर्तते न तदेव अनुमानम् अस्ति। पर्वतो बह्निमान् धूमा तत्र धूमेन पर्वते बह्नेः अनुमितिः यद्यपि जायते, तो एषा अनुमितिः सर्वत्र लोक प्रसिद्धा अस्ति
अतः अत्र अलंकारत्वं नास्ति। तर्हि अलंकार प्रसंगात् कवि प्रतिभोल्लासितं कवि प्रतिभा प्रवर्तितं यत् साध्य साधनयोः वचः वर्तते तत् अनुमानम् इति स्वीकरणीयम्। त अनुमाने अनुमानम यत्र भवति तत्र द्वयोः व्याप्तिः भवति। नित्यः संबन्धः व्याप्तिः यथा यत्र यत्र धूमः तत्र तत्र वह्निः इति नियतः साहचर्य नियमः व्याप्तिः। तर्हि शास्त्रे न्याय शास्त्रे तु एषा व्याप्तिः नित्य वर्तते नित्या, किन्तु अत्र काव्यशास्त्रे तथा नास्ति। कदाचित् संबंधः भवति, स नित्यः अपि संबंधः भवितुम् अर्हति, अनित्यः व्यभिचरितः अपि संबंधः। अतएव इदम् अनुमानं काव्यानुमानं वर्तते, काव्यगतम् अनुमानं वर्तते। अस्यालंकारस्य उदाहरणं दीयते यत्र अनुमानं प्रतिभया कल्पितम् अस्ति। यत्रैता लहरी चलाचलदृशः व्यापारयन्ति भ्रुवं यत्तत्रैव पतन्ति सन्ततममी मर्मस्पृशो मार्गणाः तच्चक्रीकृत चाप मंचित सर प्रेंखत्करः क्रोधनः धावत्यग्रत एव शासनधरः सत्यं सदाशां स्मरः। अत्र उच्यते आसां नायिकानां आसां चंचलनयनानां विविधान् कटाक्षान् कुर्वतीनां नायिकानां अग्रे धावति। आसां नायिकानां अग्रे धावति। कः धावति? स्मरः, कामः धावति, सदा धावति, नित्यं धावति। एतत् सत्यं वर्तते। सत्यं कामः धावति। यत्र यत्र एताः नायिकाः व्रजन्ति तत्र तत्र तासाम् अग्रे अग्रे कामः धावति। स कीदृशः कामः? शासनधरः अस्ति, शासनस्य धरः। यत् यत् नायिकाः वदन्ति तत्तदेव कामः कुरुते। आज्ञापालकः वर्तते नायिकानाम्, आज्ञापालकः अस्ति, शासनधरः अस्ति कामः। तो नायिकाः चलन्ति, तासां नायिकानाम् अग्रे तासां नायिकानाम् आज्ञायाः पालकः स्मरः धावति। कीदृशः स्मरः? तो क्रोधनः। क्रोधः यस्य वर्तते स्वभावः, क्रुद्धः, क्रोधशीलः। पुनः कीदृशः स वर्तते? तर्हि अस्ति अंचित सरप प्रेंखत्करः। अंचिताः अंचिताः अंचु गतिपूजनयोः इति धातुः वर्तते। अत्र अंचिताः पूजिताः ये सन्ति सराः। बाणानां पूजनं किम् अस्ति? बाणानां समादरः कः अस्ति? तब बाणाः यदि तूनीरे एव तिष्ठन्ति तदा तेषां सम्मानः नास्ति। यदा ते धनुषि स्थाप्यन्ते गति
वेगशीलाः भवन्ति अथवा वेगाय वेधाय उद्यताः भवन्ति तदा तेषां प्राशस्त्यं भवति। अन्यथा तो तूनीरे स्थिताः तेषां अनुपयोगात् प्राशस्त्यं नास्ति। अतः अंचिताः अर्थात धनुषी संयोजिताः ये सन्ति शराः कामः यः वर्तते स अग्रे एकस्मिन् हस्ते धनुः धारयन्नस्ति। तेषु धनुषी आयोजितेषु शरेषु प्रेङ्खन वर्तते। प्रेङ्खा इव चञ्चलः वर्तते त प्रेङ्खन वर्तते चलन वर्तते करः हस्तः यस्य। कीदृशः कामः धावति त कामः स्व करे धनु गृहीतवान् धनुषी शरान् योजितवान् तत्र शरस्य मूले तस्य करः चलन अस्ति कि आशां मम स्वामिनीनां नायिकानां आज्ञा भवेत् झटिति बाणान् अहं मुञ्चेयं तरुणान् पीडयेयं। क्रोधनः वर्तते कि झटिति आज्ञा भवेत्। तो अंचितेषु शरेषु बाणेषु प्रेङ्खन वर्तते चञ्चलः कंपमानः वर्तते करः हस्तः यस्य स क्रोधनः शासनधरः आज्ञापालकः स्मरः कामः आशां नायिकानाम् अग्रे पुरः धावति। कथं धावति तर्हि क्रिया विशेषणं दीयते चक्रीकृत चापम। चक्राकारेण परिणतः चापः धनु यस्य प्रत्यञ्चायाः दृढ़तया कर्णम यावत् कर्षणेन चक्राकारं वर्तते धनुः यस्यां धावन क्रियायां तद यथा स्यात् तथा। तो चक्रीकृत चापम वस्तुतः चक्रीकृत चापः स्मरः इति वक्तव्यम् आसीत् कि चक्रीकृतं कृतः चापः चक्राकारेण निर्मितः चापः धनु येन स चक्रीकृत चापः इति प्रथमान्तः शब्दः प्रयोज्यः आसीत् किन्तु अत्र कविना द्वितीयायाः एकवचनं प्रयुक्तं क्रियाविशेषणत्वेन अयम् अर्थः ज्ञापितः। कीदृशं धावनम् अस्ति यस्मिन् धावने चापः यः वर्तते स चक्राकारेण निर्मितः अस्ति। तो चक्री अंचित सर प्रेङ्खत्करः क्रोधनः शासनधरः स्मरः आशाम् अग्रतः धावति। कथम ज्ञायते तो तत् उच्यते तत्तस्मात् कारणात्। कस्मात् कारणात् ज्ञायते तर्हि उच्यते एताः नायिकाः यत्र यत्र स्वदृशः व्यापारयन्ति यत्र यत्र स्वकीयानि नेत्राणि वक्राणि नेत्राणि चालयन्ति तत्रैव कामस्य बाणाः पतन्ति। यत्र यस्मिन् स्थाने एताः लहरी चलाचल दृशः लहरीवत् समुद्रस्य याः लहर्यः भवन्ति ता तद्वत्
लहरीवत तरंगवत चलाचलाः याः दृशः चल कंपने धातोः नंदिग्रही पचादिभ्यो ल्यूनिन्यचः इति पाणिनि सूत्रेण अत्र चलः इति अच प्रत्ययः जातः, पुनः द्वित्वं जातम् आक् च आगमः जातः वार्तिकेन। वार्तिकं वर्तते चरी चलीपति वदीनां वा द्वित्वं भवति, विकल्पेन द्वित्वं भवति, चल चल इति भवति। पुनश्च यत्र पूर्वस्य चल शब्दस्य आक् आगमः भवति तर्हि चलाचलः। अत्र चलः अचलः इति न विग्रहः कर्तव्यः, चलाचलः इति एकं पदं वर्तते। तो अतिशयेन चंचलाः दृशः नेत्राणि यत्र एताः चालयन्ति व्यापारयन्ति, अथवा एवं कर्तव्यं यत् चलाचल लहरी चलाचल दृशः इति एताः नायिकाः या सन्ति तासामेव विशेषणं वर्तते। यतो हि व्यापारण क्रियायाः कर्म अग्रे भ्रूः वर्तते। तो लहरीवत चलाचलाः अतिशयेन चंचलाः सन्ति दृशः नेत्राणि यासां ताः एताः नायिकाः यत्र स्वकीयं भ्रुवं व्यापारयन्ति, स्वकीयं भ्रुवं चालयन्ति, और यत् तत्रैव अमी बाणाः सन्ततं मार्गणाः पतन्ति, मार्गणाः बाणाः पतन्ति, ये तीक्ष्णाः सन्ति मर्मस्पृशः हृदयादि मर्मस्थलभिदः ये मार्गणाः सन्ति, हृदय विदारिणः ये बाणाः तत्रैव पतन्ति। यत् यस्मात् कारणात् लहरी चलाचल दृशः एताः स्वभ्रुवं यत्र व्यापारयन्ति सक्रियां कुर्वन्ति, भ्रुवं चालयन्ति, तत्रैव मर्मस्पृशः बाणाः अत्र निपतन्ति। तस्मात् कारणात् अत्र यनुमीयते यत् आसां नायिकानां पुरः क्रोधनः शासनधरः स्मरः चक्रीचिकृत चापं यथा स्यात् तथा धावति। अत्र यत्पदेन तत्पदेन च वाक्यार्थयोः साध्य साधन भावः उक्तः। क्वचन साध्य साधन भावः अर्थः भवति, क्वचन शाब्दः भवति। यदि उच्यते पर्वतः धूमवान्, पर्वतः वह्निमान् धूमवान्, तो अत्र हेतुवाचकः पंचम्यादि नास्ति, अतः अर्थः साध्य साधन भावः भवति। यदि उच्यते पर्वतः वह्निमान् धूमात्, तो पंचम्या हेतुः उक्तः। यदि एवं उच्यते यस्मात् पर्वते धूमः तस्मात् तत्र वह्निः, तर्हि अत्र यत्तत् सब शब्दाभ्याम साध्य साधन भावः यः वर्तते द्वयोः पदार्थयोः वह्नि धूमयोः स वाच्यः भवति। तन्वानालङ्कारः अपि तथैव यत्र वाच्यः वर्तते यत्तत् पदाभ्याम एष वाच्यः वर्तते। तर्हि पूर्वार्धे साधनम् उक्तम्। भ्रू व्यापाराधिकरणं यत् वर्तते तत्रैव मार्गणपतनं भवति। तस्मात् अत्र अनुमीयते यत् आसाम् अग्रे कामः
तादृशः कामः धावति। तर्हि एतासां नायिकानां पुरः स्थानं यत् वर्तते तत् स्थानं वर्तते पक्षः। तस्मिन् स्थाने कामस्य, क्रुद्धस्य कामस्य धावनं वर्तते साध्यम्। तत्र साधनम् अस्ति भ्रूव्यापाराधिकरणे तस्मिन्नेव स्थाने मार्गपतनम्। एतन्नायिकाग्रस्थानम् क्रुद्ध धावत कामवत वर्तते। भ्रू व्यापार समानाधिकरण काम मार्गण पातात। एवं अत्र अनुमानम् अस्ति यत् तद्भ्यां व्याप्तिः अपि सूचिता। एषा व्याप्तिः कविकल्पिता वर्तते, वस्तुतः लोके तथा नास्ति। अनुमानाकारः लिखितः वर्तते एताः पुरोधावत तथाविधमदनाः। अन्येन टीकाकारेण अनुमानं प्रदर्शितम्। एताः कीदृश्यः सन्ति? तर्हि एताः नायिकाः एव पक्षत्वेन स्वीकृताः, यतो हि तेषाम् अग्रे धावति। तो पुरोधावत तथाविधमदनाः सन्ति। अग्रधावत मदनवत्यः एताः सन्ति। तो नायिकाग्रे तथाविध मदनस्य धावनं साध्यम्, यतो हि तस्मिन्नेव स्थाने भ्रूव्यापारः भवति, काममार्गणः पतति। अर्थात् एताः नायिकाः यम यम पश्यन्ति, यत्र यत्र पश्यन्ति, तत्र तत्र सर्वे तरुणाः, तस्मिन् स्थाने विद्यमानाः सर्वे तरुणाः आहताः भवन्ति, कटाक्षैः घातयन्ति। तो पुरोधावत तथाविधवदनाः एताः सन्ति। मर्मभेदी बाणपात व्याप्य भ्रूव्यापारकत्वात्। मर्मभेदी यः वर्तते बाणपातः, तेन बाणपातेन व्याप्यः यत्र वर्तते भ्रूव्यापारः, तो एतादृशः भ्रूव्यापारः तत्र भवति। अतः एताः पुरोधावत तथाविधमदनाः सन्ति। मर्मभेदी बाणपात व्याप्य भ्रूव्यापारकत्वात्। इत्थम् अत्र अनुमानवाक्यं पृथक् पृथक् रूपेण सरल रूपतयापि निर्मातुं शक्यते। रुद्रटः यः वर्तते स रुद्रटः अनुमानस्य भेदं करोति। कदाचित् साध्यस्य उक्तिः पूर्वं, साधनस्य उक्तिश्च पश्चात्। स अन्यः अनुमानप्रकारः। अत्र तु पूर्वं साधनस्य उक्तिः पश्चात् साध्यस्य उक्तिः अस्ति, तो अन्यः प्रकारः। तर्हि साध्यस्य पूर्वोक्तौ साधनस्य पश्चादुक्तौ अथवा साधनस्य पूर्वोक्तौ साध्यस्य पश्चादुक्तौ कश्चन चमत्कृति विशेषः न भवति। अतः एतादृशः अनुमानस्य भेदः न स्वीकरणीयः इति रुद्रटस्य मतं निराकरोति मम्मटः। साध्य साधनयोः पौर्वापर्य विकल्पे
न किंचित वैचित्र्यम, वैचित्र्यम एव अलंकारः भवति, चमत्कृतिः एव अलंकारः। तो पौर्वापर्येण पौर्वापर्य वैपरीत्येन कथनेपि तत्र चमत्कारः तादृशः एव भवति। अतः न तथा दर्शितम्, अर्थात तथा तेन प्रकारेण रुद्रटवत् अनुमानस्य भेदः न प्रदर्शितः। इदं यत् पद्यं वर्तते जत्रैतालहरिचराचलदृशः, अत्र या अनुमितिः वर्तते सा अनुमितिः कवि प्रतिभया उल्लासिता अस्ति। यतो हि लोक व्यवहारे क्वचिदपि न दृश्यते यत् यत्र एताः नायिकाः भ्रूव्यापारं यत्र कुर्वन्ति तत्र बाणाः वस्तुतः पतन्ति। वस्तुतः विवक्षा वर्तते येषां कटाक्षैः आहताः अनेके कटाक्षपात विषयाः तरुणाः भवन्ति इति। एवं अनुमानालंकारः एवं अत्र प्रतिपादितः मम्मटेन तदिह यथामति उक्तम्। अस्य पद्यस्य अनुमान वाक्य प्रकारः यः वर्तते स स्वयमपि निर्मातुं शक्यते। तद्विषये किञ्चित् अपरस्मिन् दिने प्रतिपादयिष्यामि। अस्तु, अद्य एतावदेव।